ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम य एक इद्धव्यश्चर्षणीनामिन्द्रन्तङ्गीर्भिरभ्यर्च्य आभिः यः पत्यते वृषभो वृष्ण्या आवान् सत्यः सत्त्वा आपुरुमायः सहस्वान् तमुनः पूर्वे पितरो नवग्वाः सप्त विप्रा आसो अभिवाजयन्तः नक्षद्दाभन्ततुरिं पर्वतेष्ठामद्रो ओघवाचं मतिभिश्यविष्ठम् तमीमह इन्द्रमस्य राजः पुरुवीरस्य नृवतः पुरुक्षोः यो अस्क्रुधो युरजरस्वर्वान्तमाभरहरिवो मादयध्यै तन्नो विवो ओचो यदि ते पुरा चिज्जरितार आनशः सुम्नमिन्द्र कस्ते भागः किं वयो ओदुध्रखिद्वः पुरुहूत पुरुवसोऽसुरग्नः तं पृच्छन्ते वज्रहस्तं रथेष्ठामिन्द्रं वेपि वक्वरीयस्य नूगीः तु विग्राभन्तु विकूर्मिं रभोदाङ्गातुमिषे नक्षते तुम्रमच्छ अयाहत्यं मायया आवावृधानं मनोजुवा आश्वतवः पर्वतेन अच्युताचिद्वीळितास्वो ओजो रुजो विदृह्हादृशताभिरप्शिन्न तं वो ओधिया नव्यस्याशविष्ठं प्रत्नं प्रत्नवत्परितं स यध्यै स नो वक्षदनिमानः सुवंहेन्द्रो विश्वान्यतिदुर्गः आणे आजना आयद्रुह्वणे पार्थिवानि दिव्यानि दीपयोऽन्तरिक्षा तपा आवृशन् विश्वतः शोचिषा तान् ब्रह्मद्विषे शोचयक्षामपश्च भुवो जनस्य दिव्यस्य राजा पार्थिवस्य जगतस्त्वेष सन्दृक् धिष्वज्रं दक्षिण इन्द्रहस्ते विश्वा अजुर्यदयसे विमायाः आसंयतमिन्द्रणः स्वस्ति शत्रुतोर्या आय बृहतेममृध्रां यया दासान्यार्या आनिवृत्राकरो वज्रिन्सुतुकानाहुषाणि स नो नियुद्भिः पुरुहूत वेधो विश्ववा आराभिरागहि प्रयज्यो न या अदे एवो वरतेन देव आभिर्याहितो यमामद्यद्रिक् ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्।